नमो नमः सुप्रभातं भवतां सर्वेषां स्वागतम्। अद्य अयोध्याकाण्डं तस्मिन् तृतीयसर्गः पठ्यते। गतवर्गे द्वितीयसर्गं पठितवन्तः वयम्। इदानीं मङ्गलश्लोकेन आरम्भः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ उत्तिष्ठ भद्रं ते गमनाय अभिरोचय। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां स्थास्यन्ति गिरय यावत् सरितश्च महीतले रामायण कथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावत् ऊर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो यज्ञैरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्तिः क्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य केह्यगुणा देवि वने वाप्यथवा पुरे। अनुवर्तयामः अस्माकं पठनं। तृतीय सर्गे रामस्य गतवर्गे द्वितीयसर्गे किं पठितवन्तः वयं राज्ञः दशरथस्य रामं यौवराज्यदान इच्छा विषयकः मन्त्रिभिः सह संवादः। रामस्य यौवराज्याभिषेकार्थं सर्वानुमतिः राज्याभिषेकार्थम् आवश्यक उपकरणानां संग्रहे दशरथस्य अनुज्ञा इति अस्ति। तर्हि तत् तृतीयसर्गं पठामः। गतवर्गे द्वितीयसर्गे किं वयं दृष्टवन्तः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं लोकपालोपमं नाथमकामयत मेदिनी कथं भूमिः अपि उत्तमोत्तमगुणसम्पन्नं रामं कथं कामयते नाथं कथं प्रजाः अपि कथं ते सर्वाः प्रजाः ताः अपि कथम् इत्युक्ते पौरजनाः ते सर्वे अपि कथं रामस्य गुणानां श्रेष्ठ गुणानां वर्णनमस्ति तत्र द्वितीयसर्गे। इदानीं तत् श्रुत्वा सहजतया दशरथः सन्तुष्टः भवति वा न भवति वा भवन्तः किं चिन्तयन्ति? सः पूर्वं जानाति परन्तु ज्ञातुं जिज्ञासुः श्रोतुम् इष्टवान् किल तेषाम् अभिप्रायः कः इति श्रोतुम् इष्टवान् तदेव वैशिष्ट्यम् आसीत् द्वितीयसर्गस्य किल। इदानीं तदेव अत्र रामम् इन्दीवरश्यामं सर्वशत्रुनिबर्हणं पश्यामो यौवराज्यस्थं तव राजोत्तमात्मजं तव पुत्रं वयं यौवराज्यस्थाने द्रष्टुमिच्छामः इति वदन्ति। तेन तस्य इदानीं निश्चयबुद्धिः भवति इदानीं किल दशरथस्य।
मुदा अभिषेक्तुं वरद त्वम् अर्हसि। इदानीं सर्वेषामपि अभिप्रायं संगृह्य अनुज्ञामपि संगृह्य दशरथः इदानीं निश्चयात्मिक बुद्ध्या अग्रे किं वदति इति वयं तृतीयसर्गे पठामः इदानीम्। अस्तु, इदानीं सर्वे ते नृपाः सर्वे ते नृपतयः ते बद्धाञ्जलिं कृत्वा वदन्ति किल इदानीं रामस्य विषये उत्तमगुणकीर्तनं ते कुर्वन्ति। ततः दशरथः किं करोति इति अग्रे पश्यन्तु। तेषाम् अञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्य अब्रवीत् राजा तेभ्यः प्रियहितं वचः। अहो अस्मि परमप्रीतः प्रभावश्च अतुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्थम् इच्छथ। यौवराज्यस्थाने इच्छत एतत् भवन्तः अपि कृपया अनुवदन्तु। श्लोकद्वयं तेषाम् अञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्य अब्रवीत् राजा तेभ्यः प्रियहितं वचः। तेषाम् अञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्याब्रवीद् राजा तेभ्यः प्रियहितं वचः। अहोस्मि परमप्रीतः प्रभावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्थमिच्छथ। अहोस्मि परमप्रीतः प्रभावश्चातुलो मम यन्मे यन्मे ज्येष्ठं प्रियं पुत्रं पुत्रं यौवराज्यस्थमिच्छथ। धन्यवादः, सम्यक्। इदानीम् अहो अस्मि परमप्रीतः इति वाक्यं पश्यन्तु भवन्तः। कथं तत् श्रुत्वा रामस्य गुणान् यत्र यत्र रामस्य गुणान् वयं शृण्मः संपूर्ण रामायणे अपि तत्र तत्र वाल्मीकेः भक्तिभावम् अतीव भवति। वाल्मीकि रचना तदेव अत्र अस्माकमपि भक्तिः भवति। कथं पूजामपि कुर्मः इत्युक्ते रामायण गुणसङ्कीर्तनमपि अस्माकं पूजाविधानमिव भवति। अतः परमप्रीतः अपि भवति सः। किमर्थमित्युक्ते परमप्रीतः भवति दशरथः अपि। इदानीम् अञ्जलिपद्मानि प्रगृहीतानि सर्वे अपि इदानीम् पद्मानि बद्धानि इति अर्थः। प्रगृहीतानि इत्युक्ते बद्धानि। तादृशहस्तयुगलं सर्वेषामपि भवति किल। यदा ते रामस्य कीर्तनं कुर्वन्ति तदा अपि तेषां तादृशभावः भवति एव। तत्सर्वं दृष्ट्वा प्रतिगृह्य इत्युक्ते स्वीकृत्य अङ्गीकृत्य तत्सर्वं सत्काररूपभावं प्रतिसत्कारं कृत्वा इति अर्थः अस्ति। इत्युक्ते ते अपि सत्कारं कुर्वन्ति दशरथस्य। इदानीं दशरथ अपि तेषां प्रियं यत् वदति तदपि प्रतिगृह्य अब्रवीत् राजा तेभ्यः प्रियहितं वचः। यदा प्रियहितं वचः वदति तदा एव प्रतिसत्कारमेव रूपं भवति किल। एवं परस्परं सत्कारभावं कथं भवति इति प्रथमवाक्ये अस्ति। द्वितीयवाक्ये अहो अस्मि परमप्रीतः। कियान् आनन्दः अस्ति मम, कियान् मम सन्तोषः अस्ति इति वक्तुं कदाचित् न शक्नुमः किल। तदा एवं वक्तव्यम् अस्ति, अहो परमप्रीतः अस्मि अथवा परमप्रीता अस्मि इति भावः। रामायणे अस्माकं दैनन्दिनभाषे व्यवहारभाषे कथं भावप्रकटनम् अस्माकमपि भवति इति अत्र स्पष्टं भवति। वयमपि परमप्रीतः अस्मि अथवा स्त्रीलिङ्गरूपे परमप्रीता अस्मि एवं भावम् अत्र ज्ञातुं वयं शक्नुमः। प्रभावश्च अतुलः मम। इदानीम् अहं ज्ञातवान् मम प्रभावः अतुलः अस्ति इत्युक्ते विशालः महान् मम प्रभावः इत्युक्ते
इत्युक्ते वंशप्रभवः रामः इति एव कारणं न, तत्र गुणयुक्त प्रजानां हितं यत्र भवति तत्र प्रभावयुक्तं भवति किल, कार्याणि अपि प्रगतिः अपि सर्वमपि एवं प्रभावः च अतुलः मम इति सः वदति। इत्युक्ते सर्वे अपि ऐकमत्येन एतत् श्रेष्ठकरं श्रेयस्करम् इति सर्वे अपि वदन्ति इति। यत् किमर्थं प्रभावशातुलः प्रमपितः किमर्थम् इत्युक्ते मम ज्येष्ठं प्रियं पुत्रं यौवराज्यस्थाने भवन्तः इच्छन्ति, अतः मम अहमपि परमप्रीतः इति वदति। इति प्रत्यर्चितान् राजा ब्राह्मणान् इदमब्रवीत् वसिष्ठं वामदेवं च तेषामेव उपशृण्वताम्। चैत्रः श्रीमान् अयं मासः पुण्यः पुष्पितकाननः यौवराज्याय रामस्य सर्वमेव उपकल्प्यताम्। प्रत्यर्चितान् प्रत्यर्च्य तान् सर्वान् सत्कृत्य राजा ब्राह्मणान् तान् सर्वान् इदम् अब्रवीत्। ये ते सर्वे गुणकीर्तनं कुर्वन्ति सर्वे तान् अपि वदति। तान् सर्वान् प्रत्यर्च्य ब्राह्मणान् इदम् अब्रवीत्। किं वदति इत्युक्ते विशिष्य कान् उद्दिश्य वदति इत्युक्ते ब्राह्मणान् उद्दिश्य वदति। विशिष्य यदा वसिष्ठः वामदेवः अपि तत्र शृणुतः उभौ अपि तेषामेव उपशृण्वताम्। किं वदति ब्राह्मणान् वसिष्ठं वामदेवम् एतान् सर्वान् किं वदति दशरथः इत्युक्ते चैत्रमासः इदानीम् अग्रे अस्ति किल। चैत्रमासः इत्युक्ते नातिदूरं कालः अपि नातिदूरः। श्रीमान् अयं मासः चैत्रः इत्युक्ते शुभसूचकमेव श्रीमान् इति अस्ति। पुण्यः मङ्गलः पुण्यः। यस्मिन् काले काननानि वनानि सर्वाणि अपि पुष्पितानि भवन्ति किल। तादृश सुन्दरकाले मनोहरकाले यौवराज्याय रामस्य सर्वमेव उपकल्प्यताम्। उपकल्प्यताम् इत्युक्ते सिद्ध्यतां, सर्वं सिद्धं कुर्वन्तु इति अस्ति। उपकल्पते इत्युक्ते साधनानि सामग्री सर्वम् आनयति तत्र कार्यनिमित्तं, तदेव अत्र अस्ति। सज्जीकरणं सर्वाणि अपि वस्तूनि आनाय्य सज्जीकरणम् इति भवति, तत् सर्वम् उपकल्पनम्। उपकल्पनमपि उत्तमपदम् अस्माकमपि। यौवराज्याय रामस्य सर्वमेव उपकल्प्यताम्। राज्ञः तु उपरते वाक्ये राज्ञः वाक्यम् अस्ति किल, दशरथस्य वाक्यम् अस्ति। यदा वाक्यस्य समाप्तं भवति, उपरतं भवति वाक्यम् इत्युक्ते उपरतम् इत्युक्ते समाप्तं, वाक्यं समाप्तं भवति। सति सप्तमी यदा वाक्यं समाप्तं भवति तदेव राज्ञः वाक्ये समाप्ते इत्युक्ते उपरते। राज्ञः तु उपरते वाक्ये किम् अभवत् तत्र सभायाम् इत्युक्ते जनघोषः महान् अभूत्। सर्वे अपि यदा सन्तुष्टाः भवन्ति, उत्तमं एतत् वाक्यं शृण्वन्ति, यौवराज्याय रामस्य एव यौवराज्याय उपकल्प्यताम् इति वाक्यं शृण्वन्ति, तदा सन्तोषः यत्र जनयति तत्र जनघोषः भवति किल। परस्परं सन्तुष्टाः ते किमपि वदन्ति, महान् जनघोषः अभवत्। शनैः तस्मिन् प्रशान्ते, इदानीं जनघोषः अपि शनैः प्रशान्तं यदा भवति तदा जनघोषे प्रशान्ते इत्युक्ते यदा जनघोषे समाप्ते तदा जनाधिपः किं करोति दशरथः वसिष्ठं मुनिशार्दूलं राजा वचनम् अब्रवीत्। किं वदति वसिष्ठं राजा, अग्रे पश्यन्तु। अभिषेकाय रामस्य यत् कर्म स परिच्छदम् तदद्य भगवान् सर्वम् आज्ञापयितुमर्हति इति वदति।
रामस्य अभिषेकाय यत् यत् कार्यं भवति सपरिच्छदम् इत्युक्ते सामग्रीयुक्तं वस्तु यत् यानि यानि वस्तूनि आवश्यकं तत् सर्वं परिच्छदं तत् युक्तम् इति सह परिच्छेदन सह यत् कर्म आवश्यकं भवति तत् अद्य भगवान् सर्वम् आज्ञापयितुमर्हसि। वसिष्ठ एव भगवान् इत्युक्ते गुरुः, हे गुरो इति सर्वम् आज्ञापयतु भवान् इति आज्ञापयितुम् अर्हति इति वदति। तत् श्रुत्वा भूमिपालस्य इत्युक्ते दशरथस्य तत् श्रुत्वा वाक्यं दशरथस्य वाक्यं श्रुत्वा वसिष्ठः मुनिसत्तमः मुनीनां श्रेष्ठः वसिष्ठः आदिशति आदिदेश अग्रतः अग्रे राज्ञः स्थितान् युक्तान् कृताञ्जलीन् तत्र सेवकाः भवन्ति किल कार्यं ये कार्याणि कुर्वन्ति भटाः सेवकाः ते अञ्जलिं बद्ध्वा सिद्धाः भवन्ति किल तान् सर्वान् अग्रतः वसिष्ठः किं करोति आदिशति आदेशं करोति आदिदेश आदिशति किं वदति सुवर्णादीनि रत्नानि बलीन् सर्वौषधीः अपि शुक्लमाल्यानि लाजांश्च पृथक् च मधुसर्पिषी आहतानि च वासांसि रथं सर्वायुधानि अपि किं किम् आनेतव्यम् इति अत्र वर्णनं करोति। सर्वायुधानि अपि चतुरङ्गबलं चैव गजं च शुभलक्षणं चामरव्यजनं चामरव्यजने द्वे च उभे ध्वजं छत्रं च पाण्डुरं श्वेतवर्णयुक्तं छत्रमपि ध्वजमपि शतकुम्भानाम् अभिषेकार्थं कुम्भानि आवश्यकं भवति किल कुम्भाभिषेकं भवति किल शतं शातकुम्भानां शतानि कुम्भानि कुम्भानाम् अग्निवर्चसाम् इत्युक्ते तत् अग्निः इव भवन्ति तत्र पात्राणि यत्र जलं भवति जलेन अभिषेकं भवति उपस्थापयत प्रातः अग्र्यगारे महीपतेः किं किम् उपस्थापयत किं किम् उपस्थापयन्तु भवन्तः सर्वे इत्युक्ते कानि कानि वस्तूनि अत्र आनयन्तु इति अर्थः अस्ति। उपस्थापयतु इत्युक्ते वस्तूनाम् आनयनं तत्र स्थापनम् इति उपस्थापनम् इति अस्ति। कानि कानि वस्तूनि आनयन्तु इति अत्र आरभ्य वदति सुवर्णादीनि रत्नानि अत्र आरभ्य तत्र क्रियापदम् उपस्थापयत कुत्र इत्युक्ते अग्र्यगारे इति अस्ति। अग्र्यगारे इत्युक्ते अग्निगृहं यत्र भवति यज्ञकार्यम् अभिषेककार्यं यत्र भवति तत् अग्निगृहम् इति एव अत्र तत्र प्रातःकाले एव सर्वम् आनयतु इति अत्र सारांशः। परन्तु पश्यतु दीर्घं वाक्यमस्ति उपस्थापयते इति अत्र अस्ति क्रियापदम्। इदानीं पश्यामः किं किम् आनयतु इति। सुवर्णादीनि इत्युक्ते सुवर्णनिर्मितानि रत्नानि अपि इत्युक्ते श्रेष्ठानि महार्हाणि इति अर्थः। महार्हम् इत्युक्ते है क्वालिटी। एवं पूजाद्रव्याणि बलीन् इत्युक्ते पूजाद्रव्याणि सर्वौषधीः समस्त भोजनं वा अथवा औषधि इत्युक्ते यत् अस्माकं वृक्षेभ्यः यत् यत् यानि यानि वस्तूनि वृक्षेभ्यः वयम् आनयामः किल तानि सर्वाणि अपि औषधीः अपि अस्ति। इत्युक्ते भोजनवस्तूनि वा अथवा धान्यानि वा तत्सर्वम् औषधाः अपि। शुक्लमाल्यानि तत् माला भवति किल पूजार्थं माला शुक्लवर्णमाला भवति किल तदेव शुक्लमाल्यानि। लाजांश्च इत्युक्ते अस्माकं यत्र यत्र अस्माकं पूजा भवति तत्र पुलिहोर भवति किल अस्माकं
तथैव लाजांश इत्युक्ते किमपि अस्ति तादृश भोजनवस्तूनि अस्ति तत्, परन्तु इदानीं वयं न जानीमः। तादृश किमपि लाजांश्च इत्युक्ते भोजनपदार्थं, परन्तु बहु प्रसिद्धं, रुचिकरं, सर्वे अपि बहु इष्टं खादन्ति इति लाजांश्च। पृथक् च मधुसर्पिषी, मधु इत्युक्ते हनी, सर्पिषी इत्युक्ते घी and milk products. When they both are combined, when ghee and honey are combined, it is just heaven for some people just to eat that little bit. So Lajansha, Prutaksha, Majusarvishi, as you listen to this, it will be like you will get a lot of lala jalam bhavati, mukhe jalam bhavati, oh aham ita sarvam bahu ruchikaram asti iti tadrisha bhavah atra asti. पुनः आहतानि च वासांसि इत्युक्ते वासांसि इत्युक्ते वस्त्राणि, वासांसि जीर्णानि यथा विह, वस्त्राणि आहतानि, आहतानि, हतानि इत्युक्ते पुरातनानि, तत्र not ironed, not pressed, old. Ahatani ityukte brand new, pressed very well, ironed and all that stuff. Ahatani cha vasamsi ityukte high quality clothing with brand new and well ironed, and so that is how you should express in your dina dina vyavahare api. Ramayane bahu sahayam bhavati asmakam. Katham vaktavyam. Simple things. In our daily life, we want to say well ironed, clean clothes that are not folded. I mean, all foldings and all that stuff are, all that is wrinkled. Not wrinkled is called ahatani, and also not old also. So these types of things are the fringe benefits of studying Ramayana and Puranas, because in our daily lives we can use some of these. Ahatani cha vasamsi ratham sarvayudhani. Idanim ratham api anayanti, sarvayudhani api anayanti. Chaturanga balam. Tatra chaturanga balam ityukte sainya yuktam tat balam. Gajam cha shubha lakshanam, gajam api upasthap. All this is upasthapayata is the kriyapadam. Everything is based on this kriyapadam. Gajam upasthapayata shubha lakshanam, chamara vyajane upasthapayata ubhe. Chamara vyajane ityukte vyajanam ityukte tat grishma kale sevam kurvanti kila rajnah ityukte fan. Vijanam. Vijane dve. Chamarayuktam. Chamarayuktam is even high quality. That is Ubhe, two. Dvajam, Chatram, cha Panduram. Panduram Chatram. Shvetavarna Chatram. Shatam cha Shata Kumbhanam. Kumbhanam Agnivarchasam. Kumbhanam api yathate Agnivarchasam ityukte yada Suvarna Yukta Kumbham bhavati. Tat agni iva tatra prakashate kila prakashante. Shatam kumbhanam shatam api tatra prakashante iti eva artha asti. Shatam cha shata kumbhanam agni varchasam. Shata kumbham ityukte yatra abhishekartam uttamottama kumbham yatra bhavati tadeva asti. Hiranya shrungam rushabham. Rushabham Jantuhu tat shrungam api hiranyena alankrutam bhavati. Tadartam hiranya shrungam rushabham vyagracharma asanartam bhavati kila. Evam samagram etat samagram cha yacha anyat kinchit eshtavyam. Yacha anyat kinchit eshtavyam. Etadapi asmakam tat sarvam upakalpyatam. Tat sarvam upakalpyatam upasthapayata. So arrange everything. So that arrange upakalpate, that is a good word for you to. And that's what happens in Ramayana. When you study this, you will see some amazing words that you can use in your daily life. Upasthapayata. So bring all those to the Agnyagaram.
So this is another nice word for you. Yaccha anyat kinchit. Idanim etat sarvam uktam. Parantu yat anyat kinchit eshtavyam. If anything else is necessary and desired and important, all that is covered in this word eshtavyam. So that is another nice word for you. Yaccha anyat kinchit eshtavyam. इत्युक्ते यत् अपेक्षितं यत् आवश्यकं यत् इच्छन्ति तत् सर्वम् एष्टव्यम् इति तत् सर्वम् उपकल्प्यताम् उपस्थापयन्तु कुत्र उपस्थापयन्तु तत् सर्वं प्रातः काले आज्ञगारे इति यत्र यज्ञकार्यं भवति पूजा एतादृश उत्सवाः भवन्ति बृहत् स्थलं यत्र भवति अंतःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्रग्भिः अर्च्यन्ताम् कथम् अलङ्कार अर्चनं कथम् अंतःपुरस्य द्वाराणि अपि सर्वस्य नगरस्य अपि चन्दनस्रग्भिः स्रग्भिः इत्युक्ते स्रग् इत्युक्ते माला यथा पूर्वमपि शुक्लमाल्यानि इति अस्ति किल तथैव अत्र चन्दनमपि माल्यानि अपि तैः अर्च्यन्ताम् धूपैश्च घ्राणहारिभिः उत्तमधूपः किं करोति घ्राणं मनोहरं कारयति अस्माकं नासिका अपि आनन्दम् अनुभवति इत्येव घ्राणहारिभिः धूपैश्च प्रशस्तम् अन्नम् अपि भोजन अपि प्रशस्तम् इत्युक्ते अतीव प्रशस्तम् इस् अनदर गुड वर्ड फॉर यू Prashastam, Maharham is high quality, super good. So that is how you use these words. Maharham, Prashastam, Annam, Gunavat, that is another word. High quality, super good. All that is. Sometimes we always say Uttamam, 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 right? So that is why these are helpful to us. Prashastam, Annam, Gunavat. Gunavat is also another word. गुणवत् दधिक्षीरोपसेचनं दधिक्षीर उपसेचनम् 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 इत्युक्ते यत्र भक्षणसमये अन्यत् किञ्चित् भवति तत्र उपसेचनं येन मिश्रितेन रुचिकरम् अधिकं भवति तदेव उपसेचनम् द्विजानां शतसाहस्रं यत् प्रकामम् अलं भवेत् द्विजानां ब्राह्मणानां शतसहस्र ब्राह्मणाः तत्र आगच्छन्ति. How many people we have to make this food arrangement? That is always the question we ask, no, for any event, right? So that answer is here. Okay, you told me to get this, but how much? The answer is Shata Sahasram, 100,000 Dvijanam Brahmananam Yat Prakamam Alam Bhavet. Prakamam ityukte ati anandena yada te etat sarvam aswadayanti tatra yada alam bhavet. Ityukte alam idanim am santushta asmi alam ityukte paryaptam tadrisha parimanam kurvantu iti arthas. Yat prakamam alam bhavet. Prakamam ityukte ativa ishta bhavena kama ityukte ativa ishta bhavena prakamam alam bhavet. Alam ityukte idanim truptihi asti mama iti bhavam yatha bhavati tesham dvijanam shatasahasram iti vadati. Satkrutya dvijamukhyanam shvaha prabhate pradiyatam. Satkaram krutva dvijamukhyanam brahmananam mukhyanam shvaha prabhate eva pradiyatam etat sarvam dadatu. Pradiyatam ityukte dadatu diyatam. Ghrutam, ghee, dadhi, curd, yogurt. Cha lajascha. Lajascha is that is uttama yat bhojana padartham bhavati tat idanim na janami kim tat but shrestakaram bhojana. Dakshinascha api pushkalaha. Dakshinaha api danani api pushkalani. Pushkalaha is another word for you. That is the pushkalaha. Mama prabhavaha atulaha. You heard that, no?
So those are also very useful words for you. Prabhavaha, atulaha. Sometimes you want to say a lot. How do you want to say a lot? So much. Mama prabhavaha, atulaha, dakshinaha, pushkalaha. So like plenty and plenty and plenty. How do you say that is another question that comes up in our discussions. A lot of times that comes. So these are all the words that will help you. So thus Ramayana and Mahabharata, what it does for us is just incredible in terms of our vyavahara bhasha, Samskrita bhasha, katham samyak bhavati asmakam iti बहु सम्यक् अस्ति अत्र. पुनः यदा वयं कथां पठामः तत्र क्रमशः कथं अस्माकं सर्वं विस्मृत्य वयं घ्राणहारिभिः नासिकायाः आनन्दं यत्र भवति, पुनः जिह्वायाः आनन्दं, लाइक घृतं दधि लाजाश्च, यदा यदा वचनानि वयं शृण्मः तदा तदा जिह्वायाः आनन्दः भवति. यदा आहतानि च वासांसि च वयं शृण्मः तदा किं भवति, नेत्रस्य आनन्दं भवति. चतुरङ्गबलं गजं शुभलक्षणम् एतत् लेखनमपि कथं लेखनीयं, कथम् इन्द्रियाणामपि सर्वेषामपि अस्माकं मनः अपि आकर्षकं यथा भवति तथा वाल्मीकि रचयति इति अपि अत्र आनन्दः. तत् लेखनं कथा कथम् अस्माकमपि, यदि भवन्तः अपि लिखन्ति कथां कथं लेखनीयम् इति अपि अत्र अस्ति. तादृशज्ञानमस्ति अत्र. दक्षिणाश्चापि पुष्कलाः. पुष्कलाः इत्युक्ते अतिप्रमाणयुक्ताः दक्षिणाः. सूर्ये अभ्युदितमात्रे, सूर्योदय यदा यदा सूर्यः उदयम् आगच्छति प्रभाते एव, इत्युक्ते अभ्युदितमात्रे अभ्युदयति सूर्यः. अभ्युदितमात्रे सूर्यः, यदा सूर्यः अभ्युदयति श्वः प्रभाते भविता स्वस्तिवाचनं, स्वस्तिवाचनमपि श्वः भवतु इत्युक्ते तत्र भविष्यत् कालरूपम्. ब्राह्मणाश्च निमन्त्र्यन्तां, ब्राह्मणाश्च आहूयन्तां, निमन्त्र्यन्ताम् इत्युक्ते आहूयन्तां. कल्प्यन्ताम् आसनानि च. So again, upakalpyatam, kalpyantam is a great word for you. Arrange all the chairs for their seating, because many will come. There has to be seating arrangements. So again, seating arrangements for a party, that is another thing that you will learn from Ramayana and Mahabharata. How do you say that? Dikte asanani kalpyantam, patrani upakalpyantam, handouts, keep all them ready. So these are the benefits of studying Puranas. So much Bhava Prakatana is there everywhere in this. So then Abadhyantam Patakascha. Patakam, Patakaha bhavanti kila. Flag, ityadi, decorative things. All those Abadhyantam, Abadhanam. How do you say that? How do you keep them in fixed positions, right? So that they don't fall. Is it not? Fastened. Tadrisham. So abadhyantam is that type of thing. So all these words you will know how to say in that. Thank you. Raja margascha sichyatam sechanam bhavati. Jalasechanena raja margaha tatra pushpani alankara yuktani sarvam bhavati kila. Median madhye. So decorate median so that the driving is pleasant. Highway. Rajamarga is highway. This is another one. How do you say highways? And Vithaya. Ordinary streets are different from highways. So then also there were highways. So Sichyatam, tatra landscaping.
landscaping and decorative was there then also decorative. राजमार्गस्य एकः प्रश्नः अस्ति एकक्षणम् सत्कृत्य आबध्यन्तां पताकश्च राजमार्गश्च सिच्यतां सर्वे च तालापचाराः गणिकाश्च स्वलङ्कृताः. इदानीं तालापचाराः इत्युक्ते तालं नृत्यं वाद्यं. तालम् इत्युक्ते किं किम् अस्ति? तालेन के जीवनं कुर्वन्ति? तालं कृत्वा गायकाः जीवनं कुर्वन्ति किल. पुनः वाद्यं ये कुर्वन्ति, वाद्यानि मृदङ्गम् इत्यादि ते वादयन्ति, वीणावादनम् इत्यादि, ते अपि तालमेव उपयोगं कुर्वन्ति किल. इत्युक्ते गायकाः वादयन्ति, वाद्यानि ये वादयन्ति ते सर्वे, पुनः नर्तकाः अपि ते सर्वे उपचारः इति मन्ये. किमपि तालं ये अधिकृत्य जीवनं जीवन्ति ते सर्वे अपि तत्र क्वचित् तालापचार गणिकाः इत्युक्ते स्त्रियः ये स्वालङ्कारं कृत्वा नृत्यं गीतम् इत्यादिकं तत्र कुर्वन्ति किल. ते सर्वे. So the dance teams, band teams, like that, the groups are there, so they are called ganika. Swalankruta, they are always samyak sushtu alankruta, te sarve, extremely well decorated themselves, so they are the ones. What it means is the party is getting ready. That is the meaning of this. Means there is music, there is dance, there is singing, there are dance groups, and they are all well decorated themselves. So it's bringing up that description of that utsavaha. So all this is like that. And then the highways are landscaped and patakas are fastened and all that stuff. Kakshyam ditiyam asadya tishtantu nrupaveshmanaha devayatana chaityeshu सान्नभक्ष्याः सदक्षिणाः उपस्थापयितव्याः स्युः. Again, upasthapaitavyaha. Upasthapana means getting all together. Upasthapana. Reaching that place where that is. So each place is designated now. Dvitiyam, Asadya, Kakshyam. So in the second building, all the kings may stay there. So like that, the arrangements are being detailed out here. Deva ayatana ityukte devalaya pradesheshu chaityeshu ityukte yatra वृक्षस्य अधः पूर्वं पाठाः भवन्ति किल. सर्वे तत्र पठन्ति गुरुकुले. तेषु स्थलेषु अपि पुनः वीथिषु यत्र चतस्रः भवन्ति तत्र वीथिषु अपि सर्वेषु स्थलेषु अपि दक्षिणाः भवन्तु, सान्नभक्ष्याः भवन्तु, उपस्थापयितव्याः स्युः, माल्ययोग्याः पृथक् पृथक्. एवं माल्ययोग्याः पृथक् पृथक् उपस्थापितव्याः means get all the people who are to be माल्ययोग्याः means who are how do we say, somebody we put garland on somebody, right? Like they are satkara, I mean, important, like all the important who served the community very well. So those who are devoted to community, they are always malya yogyaha, means they are invited and they put garland on them to recognize their contributions to the communities, right? So those are called malya yogyaha. So what they're saying is, invite all those who into these places, like temples, stages, wherever the stages are,
Chaitya is like where the classes take place and there's a stage there. And then bring them all there is upastapitavyaha. What should you do after you bringing them? Make sure they have plenty of gifts given to them. Sadakshinaha, Sannabhakshaha. Let all of these groups, wherever temples and all these places, plenty of Annabhakshaha. Means, when the party takes place, you have to have variety of food. So all that, let it happen. Means party everywhere, iti artha. Like throughout the city, not just in the Antapuram. So everywhere, iti atra artha asti. उपस्थापयितव्याः स्युः माल्ययोग्याः पृथक् पृथक् विविधेषु प्रदेशेषु पृथक् पृथक् सर्वे अपि दीर्घ असिबद्ध गोदाश्च इदानीं सन्नद्धाः मृष्टवाससः महाराजाङ्गनं शूराः प्रविशन्तु महोदयम् एतदपि अस्ति इत्युक्ते दीर्घ असिबद्ध इत्युक्ते असि इत्युक्ते खड्गम् इदानीं सैन्यानां वर्णनम् अस्ति पूर्वं ब्राह्मणानां अन्ये ज्येष्ठानाम् अस्ति पूज्यानाम् अस्ति इदानीं सैन्यानां वर्णनम् अस्ति दीर्घ खड्ग बद्धाः सैन्याः भवन्ति किल योधाश्च ते सन्नद्धाः इत्युक्ते तत्र ते कवचम् इत्यादिकं कृत्वा ते सन्नद्धाः भवन्ति इत्युक्ते कवचं धृत्वा sannaddaha is a very good word. How I should explain is, when you put kundalam in the ear, that is also called sannaddam. You place that and then you make sure whatever you do, you put the earring in the ear, right? So that is sannaddam. Here also, in the same way, the kavacham is also sannadha. It means something is fixed to the body, which is either it's a decoration or something. So that is how sannadha is like that. And that is the word that is used. Mrushta vasasaha. Ityukte yatra vasasaha ityukte vastrani. Mrushta vasasaha ityukte shubhram krutva इत्युक्ते सम्यक् प्रक्षालनम् इत्यादि पूर्वमपि आहतानि वासांसि इति अस्ति किल तथैव मृष्टवाससः अपि तदैव अर्थः अस्ति इत्युक्ते क्लीन् इति अर्थः अत्र तत्र सूपर् रेडी फार् ऐरन् एण्ड् एव्रिथिङ्ग् इस् मृष्टवाससः महाराजाङ्गनं शूराः तत्रापि आङ्गनम् इत्युक्ते गृहं महाराजगृहं तत्र महोदयं तत्र प्रविशन्तु के प्रविशन्तु महाराजगृहं महोदयम् इत्युक्ते उत्तमस्थलं महोदयम् इति यत्र उत्सवस्य उदयः भवति तत् स्थलं शूराः प्रविशन्तु कीदृशशूराः ते इत्युक्ते दीर्घ असिबद्ध योधाः ते शूराः सन्नद्धाः इत्युक्ते कवचधारणम् इत्यादि भवति मृष्टवाससाः इत्युक्ते तेषां वस्त्राणि अपि यूनिफार्म् मृष्टवाससाः अपि उत्तमाः भवन्ति ते शूराः प्रविशन्तु so that is the next word so this sentence and this sentence makes the shuraha pravishantu before that malya yogyaha means pujyaha so great people invite great people and give gifts that is the previous word so like that every word has its message evam vyadishya व्यादिशति इत्युक्ते आदेशं करोति इति विशेषतया आदेशं करोति इत्येव एवं व्यादिश्य विप्रो इत्युक्ते आज्ञां कृत्वा आज्ञाप्य
व्यादिश्य विप्रौ तु विप्रौ इत्युक्ते वसिष्ठ वामन विप्रौ तु क्रियाः तत्र विनिष्ठितौ चक्रतुः चैव यच्छेषं पार्थिवाय निवेद्य च सो सर्वान् अपि आदेशं कृत्वा आज्ञापयित्वा तदनन्तरं यत् शेषम् अस्ति तत् सर्वम् अपि पार्थिवाय निवेदयतः इदानीं किं वदन्तः तौ विप्रौ इत्युक्ते कृतम् इत्येव च अब्रूताम् अभिगम्य जगत्पतिम् so they approach abhigacchati इत्युक्ते they approach that is another good word abhigacchati इत्युक्ते समीपं गत्वा जगत्पतिं दशरथं गत्वा किं वदति ते इत्युक्ते only one word they say कृतं like done that's all they say that is how great they are imagine that and then he believes it and that much trust they had oh my god this is just amazing you know how briefly they say it how much they work hard and they just say done krutam ityeva cha abrutam abhigamya jagatpatim it's so powerful this krutam yatokta vachanam preetau harshayukto dvijottamau yatokta vachanam yata uktam purvam tat preetau harshayukto so when they say done they are with harshayukto they are happy to finish what they are assigned to do tataha kim karoti raja sumantram इत्युक्ते सारथि भवति सुमन्त्रः द्युतिमान् राजा दशरथः वचनम् अब्रवीत् किं वचनम् अब्रवीत् रामः कृतात्मा भवता शीघ्रमानीयताम् इति वदति रामः कृतात्मा कृतात्मा इत्युक्ते praise for Rama means he's it's just a praise for Rama that's all it is so when somebody is so well trained and gets perfected as an individual like in everything in magnitude of strength or intelligence or serving and ruling whatever it is they become expert on everything then that person is called Krutatma so Ramaha Krutatma again every time the Rama word is used you have to see the devotion of Valmiki there it is just incredible how that happens bhavata shigram aniyatam bhavata ityukte sumantrena shigram atra aniyatam iti yada raja vachanam vadati tada sumantrah kim vadati tatha iti vadati so this is another good word for you in our local languages what do we say when somebody tells us do this in Tamil we say ama ama in I think in sare sare in Telugu is sare sare what is in Kannada sare we'll say Sridhar Modaya might know it I will say agli aitu angikaromi iti artha right in Tamil what did they say in Tamil ama right okay so that is tatha in Hindi they say theek hai right theek hai satyam so like that shigram aniyatam so that is another important word for those of you who use a daily language simple tatha is a very simple word but imagine its power how many times we can use it in a day right so that is why Ramayanam is so powerful like simple daily things how we say how we express tatha iti pratignyaya ityukte pratishrutya pratignyaya ityukte प्रतिज्ञां आनयामि इति प्रतिज्ञां कुर्वन्ति किल इत्युक्ते ते कुर्वन्ति एव इति अर्थः सुमन्त्रः राजशासनात्
Ramam tatra anayam karoti. This is a very funny word I observed that you will also like it. Rathena ratinam varam. So Ramam anayam karoti. It is chakra ityukte karoti. Little akar. Anayam karoti is the word that is used here. Means anayati only, but alankaroti. We see the word, no? Alam karoti, alankaram karoti. Anayam karoti, ityukte anayanam karoti. So bringing Rama, that work he does, it's very funny to see this construction of the verb. Like, anayam plus karoti, anayam karoti. When there is a verb, anayati is already there. I don't know how this word is constructed, but it is very beautiful. Anayam karoti, rathena, anayam karoti, rathinam varam, rathinam shreshtam ramam, anayam karoti, atha. So, atha is another beautiful word. So, then that expression, when you say it, that is atha, tatra sahasinaha tada dasharatam rupam प्राची उदीच्याः प्रतीची दक्षिणा दिशा चतुर्दिशा दिक्षु चतुर्दिग्भ्यः भूमिपालकाः आगच्छन्ति. प्राच्यः उदीच्यः प्रतीच्यः दक्षिणात्यः. In India also we say North Indian, South Indian, we say no. So it's the same thing. दाक्षिणात्यः इत्युक्ते साउथ इंडियन, उदीच्यः इत्युक्ते नॉर्थ इंडियन, ईस्टर्न ईस्ट इंडियन इत्युक्ते प्राच्यः प्रतीच्यः. So these words are important for us because we usually do that in our daily language also. So this will also help us. So there are many kings who come from various places. Mlechascha, Aryascha, Mlechaha, Aryaha, all kinds of leaders. Yecha anye vana shailan tavasinaha upasam chakrire. This is also funny. Upasam karoti. Sarve tam devaha vasam yata. Means they all came to support and serve Dasharatha. That is called upasam karoti. So anayam karoti, upasam karoti, this construction is very, very interesting construction for our verb. It's a new way of forming verbs. So there's so many things that we learn from Ramayana. So this is another thing. Tesha madhye sa rajarshihi marutamiva vasavaha marutu gana devatana madhye indraha yatha prakashate एतेषां सर्वेषां मध्ये अपि दशरथः इदानीं प्रकाशते. तेषां मध्ये स राजर्षिः मरुतामिव वासवः प्रासादस्थः दशरथः. प्रासादम् इत्युक्ते that we know what prasadah is? Anybody? No? Balcony. Go ahead. Balcony. Well, something like that. In the front of the king palace, in the front palace on the top, correct, balcony only, yeah. On the top of the palace, when you walk at the top of the building, there is a balcony there, and then huge doors on the top also. So when you stand there, you see all the army and then people, temples, and all the people walking here and there, right? So there he looks how Rama is coming from there, Dasharatha. Prasada sthite, prasada sthale sthitva is called prasada staha. Dasharataha dadarsha ityukte pashyati, ayantam ityukte agachantam, agachantam shaturanta prayoga, ayantam atmajam ityukte putram,
आयान्तम् आत्मजं पुत्रं पश्यति लिटिल अकार ददर्श प्रासादस्तः दशरथः ददर्श आयान्तम् आत्मजं गंधर्वराज प्रतिमं लोके विख्यात पौरुषं गंधर्वराज प्रतिमं प्रतिमम् इत्युक्ते समानम् उपमानं समं गंधर्वराज इव लोके विख्यात पौरुषमिव प्रसिद्धं तस्य बलं पौरुषं धनुष बाणं बलं एतत् सर्वं बाहुबलं तस्य दीर्घबाहुं महासत्वं महासत्वं महाबलयुक्तं मत्त मातंगगामिनं यदा मातंग इत्युक्ते गजः मत्त इत्युक्ते यदा when the elephant is crazy, nobody can stand next to it, right? Because it's very powerful, and when it walks, its gait is very, very powerful. That is how his gait, gaminam, is the way he walks. Matta matanga gaminam, like a huge elephant is walking like that. He walks. It means a very strong and visible and also powerful. Chandrakantananam. चंद्रकांतम इत्युक्ते मनोहरं यथा चंद्र मनोहरं भवति तथा आननं फेस मुखमपि तथा मनोहरं भवति रामम् अतीव प्रियदर्शनम् this is again Valmiki's he cannot stop his devotion for Rama अतीव प्रियदर्शनं कथम् इत्युक्ते चंद्र मुखं यथा भवति तथा अतीव प्रियदर्शनं रूप औदार्य गुणैः पुंसां दृष्टिचित्तापहारिणं दृष्टि अपि हरति दृष्टि अपि हरति सर्वेषामपि किमर्थं तथा दृष्टि अपि मनः अपि चित्तमपि सर्वं किमर्थं हरति इत्युक्ते तस्य रूपं औदार्यं गुणम् अपि तथा अस्ति उदार स्वभावं रूपमपि गुणाः अपि तथा अस्ति रामस्य इति गर्माभितप्ताः पर्जन्यं लादयन्तम् इव प्रजाः कथं रामः अस्ति चेत् यदा प्रजाः गर्माभितप्ताः भवन्ति when it is too hot outside the cloud when it comes it makes pleasant the people under the cloud when standing in hot sun like that when Rama comes that pleasantness appears for them so Valmiki describes here as how hladayati Rama katam hladayati hladayan is another word is shatranta prayoga hladayantam कथं ह्लादयति इत्युक्ते आनन्दयति प्रजाः सर्वान् जनान् कथम् आनन्दयति इत्युक्ते यथा ग्रीष्म अभितप्त सूर्याभितप्त घर्माभितप्त पर्जन्यमिव इत्युक्ते मेघ इव तत्र पश्यति ददर्श कं ददर्श ह्लादयन्तम् तत् दृष्ट्वा तृप्तिं प्राप्नोति वा दशरथः इत्युक्ते यावत् पर्यन्तं समीपम् आगच्छति तावत् पर्यन्तं तृप्तिः न भवति किल यस्य प्रियं भवति when somebody likes someone so much until they come closer they are not satisfied so that is the expression here used pashyamanaha naradipaha although he is seeing samayantam he is approaching although he is seeing approaching na tatarpa na truptim prapnoti na trupyati naradipaha darshadarata means he can't wait to see him
Like that expression is beautiful here also. Na trupyati samayantam prashyamanaha naradipaha. That is how, oh my God, this is just so, this description is amazing. He is coming, he is approaching, but he is not able to contain the joy, and that is not satisfying also coming. Until he comes closer, only then it will be satisfying. That is how the description is here. Avatarya sumantrastu raghavam syandanottamat. Idanim sumantrah kim karoti ramam avatarya avatarayati nich prayogah nich syandanottamat इत्युक्ते रथात् उत्तम रथात् अवतार्य राघवं पितुः समीपं गच्छन्तं प्राञ्जलिः पृष्ठतः अन्वगात्. पितुः समीपं गच्छन्तं रामं पृष्ठतः सुमन्त्रः प्राञ्जलिः अनुगच्छति. अन्वगात् इत्युक्ते अनुगच्छति. कथम् अनुगच्छति सुमन्त्रः राघवम् इत्युक्ते प्राञ्जलिः अनुगच्छति. सः तं कैलासशृङ्गाभं प्रासादं रघुनन्दनः सः रामः. प्रासादम् इत्युक्ते पैलेस building, front side of it is called prasadam, and balconies also. So front side, the entire front side of the palace is called prasadam, and also balconies are also called as that because it is a front side. How is it Kailasha Shrungabham? Kailasha Shrunga itukte, the peaks, mountain peaks. It means high rise and like a mountain. It is the palace is like the mountain. Abham itukte samanam, upamanam, samam, abham. Kailasha Shrungabham prasadam raghunandanaha idanim arohati. He climbs up the palace. Whatever the method is, whether it is escalators or elevators or steps, whatever it is, he uses those to arohati. He goes up and up on that. Arohati nrupam drashtum sahasa tena ragavaha. Nrupam drashtum, dashratam drashtum sahasa tena ragavaha. Sta pranjalihi abhipretya pranataha piturantike. Pitu samipam gatva abhipretya ityukte pitu samipam gatva abhipretya abhigacchati samipam antike ityukte samipe pituhu antike samipam abhipretya ityukte agatya nama swam shravayan swasya nama vadati ramaha agataha iti tata vavande charanau pituhu vandate shabdasya little akara vavande pituhu charanau vandate tam drishtva pranatam parshve krutanjali putam nrupaha gruhyanjalau. Idanim anjalihi asti kila kasya anjalihi asti ramasya krutanjali putam drishtva tam dasharatah kim karoti anjalau. Anjalihi ityukte anjalihi anjalau ityukte tasmin samakrushya ityukte holds and pulls. Swajate saswaje alinganam karoti. Anjali putau eva hastam stapya samipam ramam svikrutya samakrushya akrushya ityukte akrushya saswaje ityukte alinganam karoti. Priyam atmajam priyam putram ityukte tadrisha putra vatsalyam asti dasharatasya iti artha asti. Duram drishtvapi na tatarpa na trupyati. So na tatarpa ties back to this one. Although he is coming from distance, he can't wait to see him. And then Krutanjalo Samakrushya Swaswaje Priyam Atmajam. So this is the beauty of this sentence from Natrupyati to here. So the description. And then of course Rama's Pranamaha, Vandanam, all that is beautiful.
तस्मै च अभ्युद्यतं सम्यक् गणिकाः मणिकाञ्चन भूषितं. So let me check the spelling of this. 34. मणिकाञ्चन भूषणम् अभ्युद्यतं तस्मै च अभ्युद्यतं सम्यक् मणिकाञ्चन भूषितम्. उन्नतम् अलङ्कारम् इति भवति. भूषितम् इत्युक्ते अलङ्कारम्. रुचिरम् इत्युक्ते सौन्दर्यम्. रुचिरं सुन्दरं param asanam. So asanam is the word that visheshana padam is given here. Abhyudyatam is like the seat that is not placed in a lower level, placed in a higher level. So some seats are at the higher level, some seats are at the lower levels. So that is abhyudyatam. Samyak mani kanchana bhushitam. Manayah bhavanti asane. Kanchanam, gold plated, gold decoration api bhavati kila. Alankrutam, bhushitam alankrutam. Didesha, dishati, raja. Ruchiram asanam ityukte sundaram asanam ekam dishati ityukte atra upavishatu iti artha asti. Tatha asanavaram prapya. Tadrusham asanavaram prapya vyadipayata raghavaha. Prakashate. Vyadipayata ityukte deepyate, vyadipayate ityukte prakashate. Vidipayate ityukte prakashate. Vidipayate bhutakala rupam vyadipayata raghavaha. Swaya eva prabhaya merum udaye vimalo ravihi. Yada svena prakashena. Swaya prabhaya ityukte svena prakashena meru parvate udaya samaye विमलः रविः शुद्धः पवित्रः शुद्धः विमलः रविः यथा सूर्यः उदयं करोति तथा तेन विभ्राजिता तत्र सा सभा अपि व्यरोचत. न केवलं रामः तथा प्रकाशते. Again, this is vimalah raviः. All this is our own atma description. How because the Purushottama and our Atma is also, again, this devotion of Valmiki comes back here. Tena sabha api vyarochata. This also means because of our Antaratma, the entire body of ours also is shining, right? So because of that Purushottama Rama Atma, so that also, that Vishwato Mukham, that universal meanings are always there in Valmiki's writings. So that you will always see that here. So it is not just a story, it is also our internal equipment. This Rama and Sabha and Dasharatha is the one who is within us, the one who is entertaining in Pancha Indriyas and Pancha Karma Indriyas, constantly who is entertained in that. So stuff like that. There's so many things. Everything is related to Asmakam Sharirameva. So entire Ramayana is not outside. So it will become clearer after entire Ramayana is studied. Because stuff like Yavat Paryantam Kamaha Bhavati Asmakam Antarange Tavat Paryantam Ramaha Palayitum na Shaknoti. Ravanam Hatva eva अस्माकं शरीरस्य अयोध्या शरीरस्य पालनं कर्तुं शक्नोति. तदपि अर्थः अस्ति. यावत् पर्यन्तम् अस्माकं अहङ्कारस्य कामः भवति तावत् पर्यन्तं कैकेयी यथा दूरं नयति तथा अस्माकम् आत्मा अपि दूरं भवति. पुनः कथं प्राप्यते मनः, सीता इति मनः कथं प्राप्यते इत्युक्ते ब्रह्मचर्य कामरहित आञ्जनेय स्वामी यथा भवति. केवलं स्वामी भक्ति भवति किल, कामरहितः भवति आञ्जनेय.
तेन एव प्राप्यते पुनः मनः मनः कामं हरति मनः हरति कथम् एतत् सर्वं रामायणे अस्माकम् अन्तरङ्गे यत् यत् भवति it's the story of every day so तेन विभ्राजिता तत्र सा सभा अपि विरोचत इदानीं सभा अपि प्रकाशते विरोचते इत्युक्ते प्रकाशते विमलग्रह नक्षत्र शारदी द्यौः इव इन्दुना तं पश्यमानः नृपतिः तुतोष प्रियमात्मजम् इदानीं द्यौः द्यौः इत्युक्ते स्त्रीलिङ्गरूपं परन्तु आकाश द्यौः कथम् इन्दुना चन्द्रेण कथं प्रकाशते विमलग्रह नक्षत्र नक्षत्राणि अपि ग्रहाणि अपि विमले आकाशे इत्युक्ते शुद्ध आकाशे शरत्काले शरदि द्यौः विमलग्रह नक्षत्र यथा इन्दुना यथा चन्द्रेण प्रकाशते तथा रामः अपि प्रकाशते सभा प्रकाशते क्षम्यतां सभा इज equal to द्यौः आकाशं the analogy here is sabha sa sabha vyarocata katham how is it shining is just like the way द्यौः is shining with sharadi induna chandrena tatha ramah api rama is अत्र चन्द्रेण सह उपमानमस्ति अत्र तं पश्यमानः नृपतिः तुतोष प्रियमात्मजम् now he is contented when he came closer to him पश्यमानः नृपतिः तुतोष प्रियमात्मजम् अलङ्कृतमिव आत्मानम् आदर्शतल संस्थितम् how much he is satisfied looking at Rama Priyam Putram Atmajam Nrupatihi Tutosha Santoshayati. So that analogy is given here again. It's also beautiful. This one. Yada vayam Adarsha Talam. Adarsha ityukte Darpanam. Talam ityukte the flatness is called Talam. Like Hasta Talam, Kara Talam we say flat of the palm, flatness of the palm. That is where we put our prasadam or tirtham. Because if it is not flat, then tirtham or prasadam won't stand in the hand, right? So that is called talam is a surface. So same thing, adarsha talam is that vertical surface. When you adarsha tala samsthitam, when you are in front of the mirror, adarsha tala samsthitam, what happens is after Atmanam alankritamiva, after decorating oneself in front of the mirror, what happens? They become contented. No? Alankritam means when the decoration of oneself is completed in the front of the mirror. That is alankritam. Idanim sampurnam samyak sampurnam alankaram asti idanim iti santoshaha bhavati kila. Yada tata santoshaha bhavati tatha anandam prapnoti. Nrupatihi tutosha priyamatmajam. So this is another beautiful analogy because Dasharatha is within us and Rama is also within us. All these descriptions are within us. And also when we stand in front of the mirror, it is just another form of Rama is just another form of us. So that is another meaning of this. That is why all of this Valmiki's description is universal. Alankritamiva atmanam adarshatala samsthitam satam sustitam abhashya putram putravatam varaha. Putravan asti Dasharatha. Saha putravatam varaha. He is the best of all the people who had that type of great sons. Saha putravatam varaha Dasharatha kam vadati putram
सतं सुस्थितम् आभाष्य, आभाष्य इत्युक्ते सम्भाषणम्। उवाच इदं वचः, किं वदति राजा, देवेन्द्रमिव कश्यपः, यथा कश्यपः देवेन्द्रं वदति तथा ज्येष्ठायां किं वदति दशरथः, अग्रे पश्यतु। ज्येष्ठायाम् असि मे पत्न्यां सदृश्यां, सदृशी पत्नी ज्येष्ठा मीन्स उत्तमोत्तम गुणयुक्ता इति अस्ति। सदृशी इत्युक्ते उत्तमोत्तम गुणयुक्ता इति अस्ति अर्थः। ज्येष्ठा पत्नी मम, मम इति मे, तस्यां ज्येष्ठायां पत्न्यां सदृश्यां, सदृशी पत्नी सदृश्यां सदृशः सुतः उत्पन्नः। सदृशः सुतः इत्युक्ते तत्रापि उत्तमोत्तमः सुतः इत्युक्ते युक्तः, युक्तः इत्युक्ते उत्तमगुणयुक्तः। यथा ज्येष्ठा इत्युक्ते सामान्य नास्ति किल, ज्येष्ठा पत्नी इत्युक्ते सामान्य नास्ति किल, अतः सदृशी, यथा ज्येष्ठा पत्नी भवितव्या तथैव सदृशी सा इति एकम्। पुनः तस्यां सुतः इत्युक्ते तत्रापि ज्येष्ठः सुतः सदृशः एव इत्युक्ते युक्तः एव, समर्थः एव, तथैव उत्पन्नः त्वम्, त्वम् उत्पन्नः गुणज्येष्ठः मम हे राम, आत्मजः प्रियः, मम प्रियः पुत्रः भवान्। त्वया यतः प्रजाक्षेमाः स्वगुणैः अनुरञ्जिताः, प्रजाश्च इमाः, क्षम्यताम्, प्रजाश्च इमाः इत्युक्ते इमे सर्वाः प्रजाः, एते सर्वे जनाः सुगुणैः अनुरञ्जिताः इत्युक्ते अनुरक्ताः, अतीव प्रियं ते अनुभवन्ति। तस्मात् त्वं पुष्ययोगेन यौवराज्यम् अवाप्नुहि इति वदति। यौवराज्यं प्राप्नोतु इति सन्तोषेण वदति दशरथः। पुष्ययोगेन इत्युक्ते तत् पुष्यमासकालेन इति अस्ति। एवं वदति। कामतः त्वं प्रकृत्या एव निर्णीतः गुणवान् इति वदति। इत्युक्ते त्वं कामतः इत्युक्ते अतीव, प्रकृत्या एव इत्युक्ते स्वभावतः, कामतः इत्युक्ते अतीव प्रकृत्या एव स्वभावतः निर्णीतः, सम्यक्, तथा सम्यक् निर्णीतः इत्युक्ते अतीव सम्यक् गुणवान्, गुणवान् इति वदति। गुणवान् उत्तमगुणयुक्तः। गुणवत्यपि, गुणवत्यपि गुणवत्यपि तु स्नेहात् पुत्र वक्ष्यामि ते हितम्। गुणवती अपि, यद्यपि गुणवान् भवान् तथापि स्नेहात् एकं हितं वक्ष्यामि, हितयुक्तं वचनं वदामि इति वदति। भूयः, और भूयः इज और, विनयम् आस्थाय भव नित्यं जितेन्द्रियः। यद्यपि विनयः अस्ति रामस्य, दशरथ says even more, so even more vinayam astaya bhava nityam jitendriyaha. So he just gives some advice. Kama krodha samuthani त्यजस्व व्यसनानि च परोक्षया वर्तमानः वृत्त्या प्रत्यक्षया तथा। इदानीम् अत्र किञ्चित् उपदेशं करोति पुत्रस्य। परोक्षया प्रवर्तनं यत् भवति किल, परोक्ष समये प्रवर्तनं यत् भवति तत् परोक्षया वर्तमानः वृत्त्या प्रत्यक्षया वर्तमानः अपि
अमात्य प्रभृतिः इत्युक्ते अमात्य इत्यादयः प्रभृतिः इति सर्वाः प्रकृतिः अनुरञ्जयाः यथा सर्वाः प्रकृतिः प्रजाः अपि सर्वाः प्रजाः चैव अनुरञ्जया अनुरञ्जय इत्युक्ते यथा ते प्रियम् अनुभवन्ति तथा करोतु इति अस्ति। पुनः कोष्ठागारयुधागारैः कृत्वा सन्निचयान् बहून् सम्यक् सञ्चयं करोतु। कोष्ठागारं वा युधागारं वा इत्युक्ते धनं अस्त्राणि शस्त्राणि तेषां सङ्ग्रहणम् अधिकम् अधिकं करोतु सर्वदा। इष्ट अनुरक्त अनुराग प्रकृतिः यः अतीव इष्टं प्रियं जनाः भवन्ति पालयति मेदिनीं तथा यः पालयति मेदिनीं तस्य नन्दन्ति मित्राणि लब्ध्वा अमृतमिव अमराः। तथा भूमिं पालयतु भवान् तदा किं भवति मित्राणि सर्वाणि अपि आनन्देन यथा देवाः अमृतं लभन्ते तथा ते सर्वे अपि सन्तोषम् अनुभवन्ति इति वदति। तस्मात् पुत्र त्वम् आत्मानं नियम्य एव समाचर आत्मनिग्रहणं कृत्वा समाचरः तथा आचरणं करोतु इति उपदेशं करोति। तत् श्रुत्वा सुहृदः तस्य रामस्य प्रियकारिणः एतत् सर्वं श्रुत्वा रामस्य मित्राणि भवन्ति किल ते किं कुर्वन्ति झटिति कौसल्या समीपं गच्छन्ति। एतत् सर्वं ते तत्र वदन्ति किमर्थम् इत्युक्ते कौसल्यायाः आनन्दं शीघ्रं भवतु इति शीघ्रम् आगत्य कौसल्यायै न्यवेदयन्। सा हिरण्यं च गाश्चैव रत्नानि विविधानि च सा कौसल्या हिरण्यं गाश्च रत्नानि विविधानि च व्याधिदेश प्रियाख्येभ्यः कौसल्या प्रमदोत्तमा। कौसल्या प्रमदोत्तमा हिरण्यं च गाश्चैव रत्नानि विविधानि च व्याधिदेश प्रियाख्येभ्यः कौसल्या प्रमदोत्तमा। एवं व्याधिदेश इत्युक्ते गिफ्ट्स् ददाति कौसल्या। हिरण्यं गाश्च रत्नानि विविधानि च व्याधिदेश प्रियाख्येभ्यः प्रियम् आख्यास्यन्ति ते प्रियं ये प्रियं वदन्ति तेषां पारितोषिकं ददाति कौसल्या पारितोषिकानि। अथ अभिवाद्य राजानं रथमारुह्य राघवः ययौ स्वं द्युतिं अत्र अस्ति। अभिवाद्य राजानं रथमारुह्य राघवः ययौ स्वं द्युतिं द्युतिमत्. So Dyutimat is the word. Dyutimat Veshma means Dyutimat Veshma Gruham. So this is Shatananta Prayoga, but Napumsakalinga Rupam. Dyutiman will be Pumlinga Rupam. Dyutimati Sringa Rupam. And then Dyutimat is Dyutiman, Dyutimati, Dyutimat. Dyutimat Veshma Gruham. Kantiyukta Gruham. Jana Ugaihi प्रतिपूजितः जन औघैः इत्युक्ते बहुनां जनानां प्रतिपूजनं सर्वदा स्वीकरोति रामः। ते चापि पौराः नृपतेः वचः तत् श्रुत्वा तदा लाभम् इव इष्टम् आशु नरेन्द्रम् आमन्त्र्य गृहाणि गत्वा देवान् समानर्चुः अभिप्रहृष्टाः। तदा पौराश्च अपि इष्टं लाभमिव नृपतेः तत् वचनं श्रुत्वा आमन्त्र्य शीघ्रम् आशु इत्युक्ते शीघ्रं गृहाणि गत्वा स्वगृहाणि गत्वा सर्वे अपि अतिप्रहृष्टाः ते अभिप्रहृष्टाः ते सर्वे अपि देवान् समानर्चुः इत्युक्ते देवान् पूजयन्ति। अनर्चुः इत्युक्ते अर्चनम् इत्यादिकं पूजां कुर्वन्ति देवानाम्। अभिप्रहृष्टाः आनन्दं प्राप्य नरेन्द्रम् आमन्त्र्य
इत्युक्ते नरेन्द्रस्य अनुमतिं स्वीकृत्य ते गच्छन्ति, स्वगृहं गच्छन्ति। ते पौराः सर्वे अपि। नृपतेः तत् वाक्यं श्रुत्वा कथं ते मन्यन्ते, इष्टं लाभं, स्वस्य किमपि लाभं यथा भवति तथा ते आनन्दम् अनुभवन्ति इति तृतीयः सर्गः मङ्गलश्लोकेन। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओम्, नमो नमः। धन्यवादः महोदय। धन्यवादः। धन्यवादः। नमस्ते। धन्यवादः महोदय। नमस्ते। धन्यवादः महोदय। नमस्ते। धन्यवादः।